Dhyanalinga, the highest possible manifestation of the divine. Anyone who comes into the sphere of Dhyanalinga cannot escape the sowing of the spiritual seed of liberation. This is my Guru's dream and grace. ओंकारं बिन्दु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। ओंकारं बिन्दु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। नमन्ति ऋषयो देवाः नमन्त्याप्सरसा गणाः नरा नमन्ति देवेशं नकाराय नमो नमः। नमन्ति ऋषयो देवाः नमन्त्याप्सरसा गणाः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानं परायणं महापापहरं देवं वकाराय नमो नमः। महादेवं महात्मानं महाध्यानं परायणं महापापहरं देवं वकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं